श्री गुरुभ्यो नमः। हरिः ओम्। संकष्टनाशन गणेशस्तोत्रम्। प्रणम्या शिरसा देवं गौरीपुत्रं विनायकं। भक्तावासं स्मरे नित्यं आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं चायेकदन्तं द्वितीयकम्। तृतीयं कृष्णपिंगाक्षं गजवक्रं चतुर्थकम्। लंबोदरं पंचमं चाषष्टं विकटमेव च। सप्तमं विघ्नराजं चाधूम्रवर्णं तताष्टकम्। नवमं बालचंद्रं चादशमन्तो विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसंजयः पटेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थे लभते विद्या, धनार्थे लभते धनम्। पुत्रार्थे लभते पुत्रान्, मोक्षार्थे लभते गतिम्। जपेद् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकष्टनाशन गणेशस्तोत्रम्।